ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् 39तमं दशकम्। देवानाममृतोपलब्धिप्रकारवर्णनम्। उद्गच्छतस्तव करादमृतं हरत्सु करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सत्यस्तिरोदधित देवभवत्प्रभावात् उद्यत्स्वयूथ्य कलह दितिजा बभूवुः उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोधतितदेव भवत्प्रभावात् उद्यत्स्वयोत्यकलहादितिजा बभूवुः। श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डल भङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे। श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रतिययुस्त्वदुरोजकुम्भे। का त्वं मृगाक्षी विभजस्व सुधामिमामित्यारूढरागविवशान् अभियाचतो मून् विश्वस्यते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुवेश्वसितानतानीः। का त्वं मृगाक्षि विभजस्व सुधामिमामित्यारूढरागविवशान् अभियाचतो मून् विश्वस्यते मयि कथं कुलटास्मि दैत्याः इत्यालपन्नपि सुविश्वसितानतानीः। मोदात् सुधाकलशमेषु ददत्सु सा त्वं
दुश्चेष्टितं दुश्चेष्टितं मम सहध्वमिति ब्रुवाना मम सहध्वमिति ब्रुवाना पङ्क्तिप्रभेत पङ्क्तिप्रभेत विनिवेशितदेवदैत्याः विनिवेशितदेवदैत्याः लीलाविलास लीलाविलास गतिभिः समदासुधान्तां समधासुधान्तां मोदात्सुधाकलशमेषु ददत्सु सा त्वं तुश्चेष्टितं मम सहध्वमिति ब्रुवाना पङ्क्तिप्रभेदविनिवेशितदेवदैत्याः लीलाविलासगतिभिः समदासुधान्ताम् अस्मास्वियं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीत सुदव्यलावीः अस्मास्वियं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशगो निजरूपमेत्य स्वर्भानुमर्धपरिपीतसुधं व्यलावीः. Shlokas 1 to 5 chanting practice. Ram Ram.